प्रियदर्शकेभ्यः नमः। अद्य वार्तावल्याः विशिष्टे साक्षात्कारक्रमे कश्चन विशिष्टः सङ्गणकशास्त्रविशारदः अथ भारतीयज्ञानपरम्परानुरक्तः आचार्यः अस्माभिः साधितसम्पर्कः अस्ति। तस्य नाम अस्ति प्रोफेसर् अर्णब भट्टाचार्यः महोदय। तावत् वार्तावल्याः साक्षात्कारक्रमे अहं सर्वादौ स्वागतं करोमि भवतः। नमश्च करोमि भवते। सर्वेभ्यो नमः। सर्वादौ महोदय ज्ञातुकामः अहं यत् कथं सङ्गणकशास्त्रविशारदः भवान्, विज्ञानस्य प्राक्तनः छात्रः च भवान्, कथं संस्कृतविषये तत्र रुचिमान् जातः, कथं संस्कृतसम्भाषणविषये अपि भवान् तत्र पटुः जातः? मम बाल्यकालतः एव संस्कृतविषये रुचिः अस्ति। तर्हि अधुना तु समयं प्राप्नोमि, तर्हि अहं फार्मल् कोर्सेस् अपि करोमि। कम्प्यूटेशनल् लिङ्ग्विस्टिक्स् इत्यादि विषये मम शोधकार्यमपि अस्ति। अतः लैंग्वेज साइंसेस् इत्यादि मध्ये संस्कृतस्य व्याकरण, निरुक्त, मीमांसा इत्यादि विषयस्य महान् कॉन्ट्रिब्यूशन्स् सन्ति। तर्हि एतद् विषये अहं ज्ञातुम् इच्छामि, अतः कार्यम् अपि करोमि। एक कम्प्यूटेशनल साइंस अथवा कंप्यूटर साइंस इत्यादि मम विषयः, अहं तस्य छात्रः एव। तर्हि पाणिनि अष्टाध्यायी जेनरेटिव ग्रामर, अतः संस्कृत विषये संस्कृत एवं कंप्यूटर साइंस मध्ये अंतरम अधिकं नास्ति। अतः नेचुरल कि कंप्यूटर साइंस स्टूडेंट संस्कृत मध्ये कार्यं करोति, रुचि भवति। भवता तावत् नाम विशिष्टं कार्यमपि विहितं स्यात्, नाम शोधपत्रं विलिखितं स्यात् अथवा संस्कृतसम्बद्धं किमपि विशिष्टं कार्यं कृतं स्यात्। तस्मिन् विषये भवान् दर्शकान् ज्ञापयितुमर्हति? अस्माकम् एकः कार्यम् अधुना प्रचलति, समन्वय इत्यादि इंडियन यूनिटी ऑफ इंडियन लैंग्वेजेस विषये एकः प्रोजेक्ट। तर्हि बहवः इंडियन लैंग्वेजेस सन्ति, किन्तु संस्कृतस्य तस्य मूले, तस्य केन्द्रे अस्ति। तर्हि वयम् एकः इंटरलिंगुआ इत्यादि निर्माणं करोति, जो संस्कृत प्लस प्लस इत्यादि अहं वदामि। संस्कृत तस्य केन्द्रे अस्ति, किन्तु पुनः भारतीय भाषायाः फीचर्स इत्यादि अपि तन्मध्ये योजयितुं करोमि। C++ वत् किमपि कोडिंग अस्ति वा अथवा संस्कृत? अस्तु, C++ कोडिंग अस्ति, C एक्सटेंड, सो संस्कृत एक्सटेंड, संस्कृत प्लस प्लस इंटरलिंगुआ इत्यादि अहं वदामि। अस्तु। क्वेश्चन आंसरिंग विषये, वाल्मीकि रामायणस्य क्वेश्चन आंसरिंग विषये वयं पूर्वे कार्यं कृतवन्तः। अधुना sanskrit.iitk.ac.in इत्यादि वेबसाइट अपि अस्ति। तस्य मध्ये मम प्राक्तन छात्रेण द्वारा बहवः टूल्स तन्मध्ये अस्ति। यथा छन्दज्ञानं, छन्दविषये एकं श्लोकं ददाति चेत् तस्य छन्दः किमर्थं तस्य छन्दः, लघुगुरुविषय इत्यादि। पुनः कटपयादि इत्यादि संख्यापद्धति, भूतसंख्या इत्यादि संख्यापद्धति इत्यादि बहवः विषयः sanskrit.iitk.ac.in मध्ये एवं। तत्र सम्बद्धः मम प्रश्नः, गीता सुपर साइट इति नाम्ना वस्तुतः भवतः परियोजनाविशेषः कदा एतस्य आरम्भः जातः आसीत्? गीता सुपर साइट इत्यादि प्राक्तन प्रोफेसर ऑफ IIT कानपुर प्रोफेसर TV प्रभाकर द्वारा निर्मितं। 1990s अथवा वाल्मीकि रामायण साइट अपि सन्ति। तर्हि गीता सुपर साइट मध्ये बहवः इंटरेस्टिंग फीचर्स सन्ति। यथा एकं श्लोकस्य यदि पठनीयं तर्हि इंग्लिश कमेंट्री, संस्कृत कमेंट्री, हिंदी कमेंट्री इत्यादि नानान् विषय श्लोकेन सह प्राप्यते। पुनः ट्रांसलिटरेशन फैसिलिटी अपि सन्ति। यथा वयं वदामः यत् संस्कृतस्य नाम यानि शास्त्राणि सन्ति तेषां समेषाम् उपस्थापनम् अन्तर्जाले स्यात्, तदर्थं IIT कानपुर इत्यस्य योगदानं विशिष्टम्। इतोपि किमपि अन्यत् नाम विशिष्टं किमपि योजयितुम्, अन्तर्जाले स्थापयितुं तत्र किमपि अस्ति वा? अस्माकं मनसि तु बहवः प्रोजेक्ट् सन्ति। वाल्मीकि रामायणस्य उपरि पुराण इतिहास, महाभारतस्य विभिन्न वर्षन्स् एकं प्रोजेक्ट वयं
चिन्तयामः। पुनः एकः वेब्सैट् अस्ति भारतीयज्ञानसरिता। तर्हि IKS इण्डियन् नालेज् सिस्टम् विषये बहवः आर्टिकल्स्, बुक्स्, वीडियोस् इत्यादि सर्वे भारतीयज्ञानसरिता अन्तर्जाले योजितवन्तः। तर्हि एतत् कण्टिन्यूस् प्राजेक्ट् सन्ति। अस्तु महोदय, वस्तुतः एवमासीत् परियोजनादीनां विवरणम्। अहं ज्ञातुकामः यत् IIT बाम्बे, IIT खडगपुर, IIT मण्डी इत्येतादृशानां संस्थानानाम् इव तत्र नाम संस्कृतम् आधृत्य IIT कानपुर इत्यत्र विशिष्टं केन्द्रमपि अस्ति वा संस्कृतार्थम्? IIT कानपुर मध्ये गत 10 वर्षाणि यावत् संस्कृत फॉर्मल कोर्सेस् केन्द्रं प्रचलति। सेंट्रल संस्कृत द्वारा प्रथमा दीक्षा, द्वितीया दीक्षा, सर्टिफिकेट कोर्स, डिप्लोमा कोर्स इत्यादि कोर्सेस् प्रचलति। गीता वीक्, गीता डे, अस्तु एवं आयोजनं। आमामां तर्हि बहवः अनुष्ठानाः इत्यादि भवन्ति। पुनराय बालकेन्द्र अपि चलति। वस्तुतः IKS इति विषयमादाय अथ मेंटल हेल्थ इति विषयमादाय एवमेव तत्र यतोहि भवान् सङ्गणकप्रवीणः, अतः तत्र किमपि संस्कृतसम्बद्धं तथाविधं केन्द्रम् अचिरात् उद्घाटितं स्यात् एवं वयं मन्यामहे। एवं तथा काचित् अस्ति योजना? IIT कानपुर मध्ये IKS सेण्टर् 2023 यावत् अधुना 3 वर्षः यावत् IKS रिसर्च् सेण्टर् अस्ति। तन्मध्ये बहवः विषये कार्यं वयं कुर्मः। एकः प्रोजेक्ट् आसीत् गणितविषये, नीतिविषये, कलाविषये, आयुर्वेदविषये, पुनः दर्शन विषये, स्कूल मेटीरियल, स्कूल टेक्स्ट बुक मेटीरियल प्राइमरी सोर्सेस द्वारा उपलब्ध प्रोजेक्ट इत्यादि कोर्सेस, स्लाइड्स इत्यादि निर्माणं कुर्वन्ति। किन्तु अधुना अस्माकं प्रयासः कि रिसर्च सेण्टर् तः टीचिंग सेण्टर् इत्यादि उन्नति लाभ यदि कर्तुं शक्यते तर्हि टीचिंग सेण्टर् प्रचलति चेत् वयं कोर्सेस् अपि दातुं शक्यते। IIT कानपुर स्टूडेंट्स् पुनराय PhD छात्रः अपि तन्मध्ये कार्यं कर्तुं शक्यते। अस्तु, मम अन्तिमः प्रश्नः महोदय, तत्र ये अध्यापकाः सन्ति, ये तत्र छात्राः वा सन्ति, तान् सर्वान् भवान् कथं प्रेरयते यत् वस्तुतः आधुनिकविज्ञानाय संस्कृतवाङ्मयं कथम् उपकारकम्, अतः संस्कृताध्ययनस्य आवश्यकता कियती अस्ति एतस्मिन् काले? संस्कृतं प्रयोजनीयम्, अतीव प्रयोजनीयं। कारणं अधुना यदि चैट GPT, जेमिनी इत्यादि LLM प्रोडक्ट, जेनरेटिव AI प्रोडक्ट पश्यति तर्हि यदि प्रश्नः इंग्लिश माध्यमेन, इंग्लिश लैंग्वेज माध्यमेन करोति चेत् उत्तरं सम्यक् भवति। किन्तु हिंदी अथवा अन्यान्य विषये, अन्यान्य भारतीय भाषा मध्ये करोति चेत् सम्यक् नास्ति। तो एतस्य विषये एकः टेक्निकल विषयः अस्ति, टोकेनाइजेशन इत्यादि। कंप्यूटर एल्गोरिथम सेपरेट वर्ड्स प्रोसेस सम्यक् रूपेण कर्तुं शक्यते, किन्तु प्रकृतिप्रत्यय यदि शब्दस्य लेंथ अधिकम् अस्ति, संधि अस्ति, समासः अस्ति, तर्हि न कर्तुं शक्यते। तर्हि एतस्य विषये वयं शोधकार्यं कुर्मः। समन्वय प्रोजेक्ट, द LLM प्रोजेक्ट, कि भारतीय भाषायाः जेनरेटिव AI LLM विषये यदि कार्यं करोति, सम्यक् रूपेण कार्यं करोति, तर्हि कथं प्रोसेसिंग, कंप्यूटर एल्गोरिथम प्रोसेसिंग प्रयोजनीयम्। बहुशः धन्यवादः महोदय। अत्र भवता नाम यत् किमपि अत्र उक्तं, मन्ये तेन IIT इत्यस्य नाम भारतीयप्रौद्योगिकी संस्थानस्य येऽपि छात्राः सन्ति, ये संस्कृते अनुरक्ताः सन्ति, भारतीयज्ञानपरम्परायाम् अनुरक्ताः, ते विशिष्य प्रेरिताः भवेयुः इति अहं तावत् विभावयन् अस्मि। अत्र भवते पुनरपि धन्यवादान् समर्पयामि अहं। नमश्च करोमि।